हरिः ॐ नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो अप्रातेभ्यो अप्रातवादिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सवादिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः। ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। ध्यानावाहनं समर्पयामि। विलेपनार्थे चन्दनं त्वां गन्धर्वा अखनौस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजाभ्युतवान्यक्षमादमुच्यत। चन्दनं समर्पयामि। चन्दनोऽस्य परे अक्षान्नामे मादान्तैषावपरेया अधोखात हस्तोखात स्वभानावप्यपराणाविष्ठाय मतिजो जान्वेन्द्रते हरे। अक्षदान् समर्पयामि। अहिरिव भोगैः प्रचेते बाहुञ्जायाहेतिं दरिबाधमानः हस्तगणोऽभ्यवापयोनानिपितवान् पुमान् पुमाग्ंसां परिपातु विषवतः। हलित्रा कुङ्कुमपरिमद्रव्याणि समर्पयामि। पुष्पसमर्पणं माल्यादेन सुगन्धेन मालत्यादेन वै प्रभो मया हृतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। पुष्पं समर्पयामि। अथ सायंकाले उपहारनैवेद्यं निवेदयामि।